श्रीमद् वाल्मीकिरामायणं नवमः सर्गः राजसूतयोः संवादः। एतत् श्रुत्वा रहस्यूतो राजानमिदमब्रवीत्, श्रूयतां तत्पुरा वृत्तं पुराणे च मया श्रुतम्। ऋत्विग्भिरुपादिष्टोऽयं पुरावृत्तो मया श्रुतः, सनत्कुमारो भगवान् पूर्वकथितवान् कथाम्। ऋषीणा सन्निधौ राजस्तव पुत्रागमं प्रति, काश्यपस्य च पुत्रोऽस्ति विभाण्डक इति श्रुतः। ऋष्यशृङ्ग इति ख्यातस्तस्य पुत्रो भविष्यति, सवने नित्यसंवृद्धो मुनिर्वनचरः सदा। नान्यं जानाति विप्रेन्दो नित्यं पित्रनुवर्तनात्, द्वैविध्यं ब्रह्मचर्यस्य भविष्यति महात्मनः। लोकेषु प्रतितं राजन् विप्रैष्य कथितं सदा, तस्यैवं वर्तमानस्य कालः ममभिवर्तत। अग्निं शुश्रूषमानस्य पितरं च यशस्विनम्, एतस्मिन्नेव काले तु रोमपादः प्रतापवान्। अङ्गेषु प्रतितो राजा भविष्यति महाबलः, तस्य वतितक्रमाद्राज्ञो भविष्यति सुदारुणा। अनावृष्टिसुघोरा वै सर्वलोकभयावहा, अनावृष्ट्यान्तु वृत्तायां राजा दुःखसमन्वितः। ब्राह्मणांश्च श्रुतसंवृद्धान् समानीय प्रवक्ष्यति, भवन्तः श्रुतकर्माणो लोकचारित्रवेदिनः। समादिशन्तु नियमं प्रायश्चित्तं यथा भवेत्। इत्युक्तास्ते ततो राज्ञा सर्वे ब्राह्मणस्सत् तमाः, वक्ष्यन्ति ते महीपालं ब्राह्मणा वेदपारगाः। विभाण्डकसुतं राजन् सर्वोपायैरिहानय, आनायतु महीपाल ऋष्यशृङ्गं सुसत्कृतं। विभाण्डकसुतं राजन् ब्राह्मणं वेदपारगं, प्रयच्छ कन्यां शान्तां वै विधिना सुसमाहितः। तेषां तु वचनं श्रुत्वा राजा चिन्तां प्रपत्स्यते, केनोपायेन वै शक्यामिहानेतुं स वीर्यवान्। ततो राजा विनिश्चित्य सह मन्त्रिभिरात्मवान्, पुरोहितममात्याश्च प्रेषयिष्यति सत्कृतान्। ते तु राज्ञो वच श्रुत्वा व्यथिता वनताननाः, न गच्छेम ऋषेर्भीता अनुनेष्यन्ति तं नृपं, वक्ष्यन्ति चिन्तयित्वा ते तस्योपायाश्च तान् क्षमान्। अनेष्यामो वयं विप्रं न च दोषो भविष्यति, एवमङ्गाधिपेनैव गणिकाभिर्षे सुतः। आनीतो वर्षयद्देवः शान्ता चास्मै प्रदीयते, ऋष्यशृङ्गस्तु जा माता पुत्रास्तव विधास्यति। सनत्कुमारकथितमेतावृद्ध्यां हृतं मया, अतः हृष्टो दशरथः सुमन्त्रं प्रत्यभाषत। यथर्प्यशृङ्गस्त्वानीतो येनोपायेन सोच्यताम्। इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे नवमः सर्गः।